यजमानस्य विश्वामित्रगोत्रोद्भवस्य राजेश कुलकर्णी नामधेयस्य तद्धर्मपत्न्याः रचनानाम्याः चिरंजीवी सत्यपराक्रम नामधेयस्य चिरंजीवीनां यजमानस्य पोतेतुलगोत्रोद्भवस्य सवार्ण नामधेयस्य तद्धर्मपत्न्याः श्यामलानाम्याः पार्थसारथि नामधेयस्य पुष्पलता नाम्याः यशस्विनी नाम्याः विश्वक् नामधेयस्य सहकुटुम्बानां यजमानस्य महदेव महर्षि गोत्रोद्भवस्य नागराज नामधेयस्य तद्धर्मपत्न्याः लक्ष्मीदेवी नाम्याः चिरंजीवी नाम्याः नागप्रवलिका नाम्याः चरणतेज नामधेयस्य चिरंजीविनां सहकुटुम्बानां नलवत्तुलोलगोत्रोद्भवस्य नरसिंह नामधेयस्य तद्धर्मपत्न्याः सुनीता नाम्याः चन्दना नाम्याः परिणीता नाम्याः वेणु नामधेयस्य चैतन्य नामधेयस्य चिरंजीविनां सहकुटुम्बानां मंडलगोत्रोद्भवस्य कृष्णय्य नामधेयस्य तद्धर्मपत्न्याः ज्ञानेश्वरी नाम्याः चिरंजीवी अनिल नामधेयस्य ज्योति नाम्याः मोहित नामधेयस्य त्रिशांत नामधेयस्य चिरंजीविनां नलवत्तुलगोत्रोद्भवस्य संपत् कुमार ज्योति नाम्याः मोहित नामधेयस्य चिरंजीविनां सहकुटुम्बानां क्षेमस्थैश्वर्य भयवीर्यायुरारोग्य अभिवृद्ध्यर्थं बेलगल गोत्रोद्भवस्य अक्किशेट्ल गोत्रोद्भवस्य हरिकृष्ण नामधेयस्य श्रीलता नाम्याः श्रीजा नाम्याः श्रीमही नामधेयस्य चिरंजीविनां सहकुटुम्बानां చేతులు జోడించండి క్షేమస్థైశ్వర్య అభయ వీర్యాయురారోగ్యాభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం మనోవాంఛాఫల సిద్ధ్యర్థం శ్రీ విష్ణు ప్రేరణయ శ్రీ విష్ణు ప్రీత్యర్థం శ్రీభూ సహిత శ్రీనివాస స్వామి అనుగ్రహ ప్రాప్త్యర్థం శ్రీభూ సహిత శ్రీనివాస స్వామి కళ్యాణ మహోత్సవాఖ్యం కర్మ కరిష్యే అసగ్నియామారుద్వృద వితస్తయార్చేకీయ శృణోహ్యా సుషోమాయ ఈశ్వరీం సర్వభూతానాం తామిహో బహ్వయోనేహ బోధ్యరోషం సమాన ఆయుః ప్రమోషేః స్థాపయామి సర్వే సముద్రాః సరితస్తీర్థాని జలదానదాః श्रियैवैनं दक्षीयमाददाति सन्ततमृचावशत्कृत्यं सन्तत्यै सन्दीयत प्रजया पशुभिर्य एवं वेद वज्रे वृषभोरराददापो देवीरिहमामावन्तो इति उदकग्रे विष्टरूपवेशेत यतो देवी प्रतिपश्याम्यावः दक्षिणं पादमवने निजे अस्मिन् राष्ट्र इन्द्रियं ददामि स्यावरुध्ये आपःपादावने निजे द्विषन्तं निर्दहन्तु स्यावरुध्यैः आपःपादावने निजे द्विषन्तं निर्दहन्तु मे अपरमन्यं पादावने निजे देवाराष्ट्रस्य गुप्त्य अभयस्यावरुध्यैः आपःपादावने निजे द्विषन्तं निर्दहन्तु मे पूर्वमन्यमपरमन्यं पादावने निजे देवाराष्ट्रस्य गुप्त्याभयस्यावरुध्यैः आपःपादावने निजे द्विषन्तं निर्दहन्तु मे मन्यमपरमन्यं पादावने निजे देवाराष्ट्रस्य गुप्त्याभयस्यावरुध्यैः आपःपादावने निजे द्विषन्तं आचमनीयमाचमनीयमाचमनीयं केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः देवस्यत्वासविदुः प्रासवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मधुमत्पार्थिवं रजः मधुद्यौरस्तु नप्यते इति प्रथमं प्रास्य केशवनारायण माधव गोविन्द विराजो दोहमसीय इति द्वितीयं प्रास्य पुनः केशवनारायण माधव गोविन्द मैदोहपत्यायै विराजः इति तृतीयं प्रास्य केशवनारायण माधव गोविन्द समोल्लमस्य पांसुरे ब्रह्मजज्ञानं रथमं पुरस्ताद्विषेमतस्सुरजो वेन आवः सबुद्धिया उपमास्य विष्टा सतश्च यो निमसतश्च विवः
ओचे मशन्तामं हृदे ओम अग्निमीळे पुरोहितं यज्ञस्य देव मृत्युजो इषे त्वोर्जे त्वा वाजवस्तो वाजवस्तो देवो वत्सविधा प्रार्पयतु श्रेष्ठते आयाहि वीतये गृणानो हव्यदातये शन्नो देवीरभिष्टाय आपो भवन्तु वीतये प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्रिं प्रतिमुञ्च शुभ्रं यज्ञोपवेदं बलमस्तु तेजः यज्ञोपवेदधारणमुहूर्तस्तु मुहूर्तो अस्तु फलसिद्धि ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयता ध्रुवं तदस्तु मित्रा वरुणा तदग्ने वयोरस्मभ्यामिदमस्तु जस्तु अशेमहे गातमुत प्रतिष्ठा तदङ्गावरगोत्रं समुच्चार्य वासिष्ठमैत्र वरुण कौण्डिन्यत्रया ऋषय त्रिप्रवरान्विद वसिष्ठगोत्रोद्भवाय ययाति महाराज वर्मणः प्रपौत्राय महाराज वर्मणः पौत्राय वसुदेव महाराज वर्मणः पुत्राय श्रीनिवास वर्मणे साक्षात् नारायणाय वराय प्रथम कन्या गोत्रं समुच्चार्य शुभं भवतु आङ्गेरतवारहस्पत्य भारद्वाज त्रयारुषे त्रिप्रवरान्वित भारद्वाज गोत्रोद्भवाम् भोजराजवर्मणः प्रपौत्रे भोजराजवर्मणः पौत्रीं महाराजवर्मणः पुत्रे महालक्ष्मीं श्रीरूपिणीं कन्या कन्यागोत्रं समुच्चार्य चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु त्रयारुषय त्रिप्रवरान्वित आत्रेयस गोत्रोद्भवां सुधीर महाराज वर्मण प्रपौत्रे सुधर्म महाराज वर्मणः पौत्री आकाश महाराज वर्मण पुत्रे पद्मावती नाम्ने महालक्ष्मी अधिष्ठात्रीं कन्यां तारयतु वर्धदा शिवापस्सन्तु अक्षतञ्जारिष्टञ्जास्तु दीर्घमायुश्रेयश्च पुण्याहं भवन्तो ब्रुवन्तो वृद्धिं भवन्तो ब्रुवन्तो स्मितां हिरण्यप्राकाराभार्द्रा ज्वलन्तीं दृप्तां दर्पयन्तीं धान्यं हस्तस्यादिगवेरधो सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके येन बद्धो बले राजा दानवेन्द्रो महाबलः कङ्कणधारणमुहूर्तस्सु मुहूर्तोऽस्तु नीललोहितं भावधिकृत्य दक्तिर्व्यज्यते तवस्तदैव दिवस सन्ध्यास्तदा रात्रयः सुमुहूर्ते सावधान लक्ष्मीनारायण ध्यान सावधान वधूरिमां समेत पश्याद सौभाग्यमस्मै दत्त्वा यादास्तं विपरेतन माङ्गल्यं बन्धुनानेन राज्यं भोज्यं वाराज्यं वैराज्यं वारमेष्ट्यं
महात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् अस्तु श्रेः मङ्गलानि भवन्तु सन्ततं श्रीरस्तु शुभमस्तु नित्यमङ्गलानि भवन्तु रमारमण गोविन्द गोत्रोद्भवस्य विश्वामित्रगोत्रोद्भवस्य राजेश नामधेयस्य तद्धर्मपत्न्याः रचनानाम्याः चिरञ्जीवी पूर्णप्रज्ञनामधेयस्य चिरञ्जीविनां सावित्रीनाम्याः चिरञ्जीविनां सह कुटुम्बानां क्षेमस्थैश्वर्यभयवीर्यायुरारोग्याभिवृद्ध्यर्थं नलवत्लगोत्रोद्भवस्य सम्पत्कुमारनाम्न्याः ज्योतिनामधेयस्य मोहितनामधेयस्य चिरञ्जीविनामधेयस्य सवारणनामधेयस्य तद्धर्मपत्न्याः श्यामलम्मनाम्याः सह कुटुम्बानां ऐश्वर्यभयवीर्यायुरारोग्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थमिष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं श्रीविष्णुप्रेरणया श्रीविष्णुप्रीत्यर्थं श्रीभूसहित श्रीनिवासस्वामी सहस्रदीपोत्सवाख्यं सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावदेतमस्तु मा विद्विषावहै ॐ शान्तिः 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 भृगर्वै वारुणिः वरुणं पितरमुपससार अदिः भगवो ब्रह्मेति तस्मायेतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिषं विशन्तीति तद्विजिज्ञासस्व तद्ब्रह्मेति स तपोतप्यत स तपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्यैव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ते अन्नं प्रयन्त्यभिषं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदिः भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति स तपोतप्यत वेदनाल